ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिम् द्वन्द्वातीतं गगनसदृशं तत् त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधिसाक्षीभूतम् भावातीतं त्रिगुणरहितम् नमामि सद्गुरुं तं नमामि श्रीरामकृष्णः तदा तदा हाजरा मह्यम् उपदेशं दातुम् आगच्छति सः मां अमीषां बालकानां विषये किमर्थं भवान् तावत् चिन्तयति इति पृच्छति एतद्विषयम् अहं भगवतीं मातः नरेन्द्रादियुवकभक्तानां विषये मया अधिकतया न चिन्तनीयं वा भगवन्तं विस्मृत्य अमीशाम् बालकानां विषये किमर्थं तावत् चिन्तनीयम् इति सः मां पृच्छन्नस्ति इति आवेदितवान् एवं मम वचनानुक्षणमेव सा स्वयं मनुष्यरूपं धृतवती अस्ति यत् तत् शुद्धात्मसु विशेषतया स्पष्टं व्यक्ता अस्ति यत् तत् च मह्यं दर्शितवती अनेन दर्शनेन अहं समाधिं लब्धवान् अमी युवकाः साक्षात् नारायणरूपिणः एव इति मया ज्ञातमस्ति अहं प्रथमवारं नरेन्द्रं दृष्ट्वा तस्मिन् देहबुद्धिः एव नास्ति इति ज्ञातवान् यदा अहं तस्य हृदये मम हस्तं स्थापितवान् तदा अनुक्षणमेव सः बाह्यज्ञानशून्यः अभवत् बाह्यप्रज्ञाप्राप्त्यनन्तरं सः किमिदं भवान् किं कृतवान् गृहे मम पितरौ स्तः इति आक्रोशनमारब्धवान् यदुमल्लिकस्य गृहे अपि एवमेव अभवत् मयि क्रमेण नरेन्द्रं द्रष्टुम् इच्छा अवर्धत मम प्राणाः तस्य कृते उत्कण्ठन्ते स्म कदाचित् अहं भोलानाथं भोलानाथः कालीदेवालयस्य कश्चन लिपिकारः अपृच्छं नरेन्द्रः इति एकः कायस्थबालकः अस्ति तस्य कृते अहं व्याकुलः भवामि यत् तत् किमर्थम् इति भोलानाथः अवदत् अस्य उत्तरं महाभारते अस्ति ये समाधिं लब्धवन्तः सन्ति ते यदा साधारणावस्थामागच्छन्ति

अहम् उन्मत्तः अभवम् इति सर्वे चिन्तितवन्तः अतः मम पगलत्वनिवारणाय मम विवाहं कृतवन्तः तदा अहम् उन्मादावस्थायामासम् आदौ मम पत्नी विषये मम किञ्चित् चिन्ता आसीत् अन्ते सा अपि अहमिव एव भवति इति मम बोधः अभवत् कदाचित् अहं श्वशुरगृहं गतवान् आसम् तदा तत्र उत्तमं कीर्तनम् आयोजितमासीत् तदा मम आध्यात्मिकानुभवानां विषये चिन्तयन् भगवतीम् अवदम् मातः यदि ग्रामस्य भूस्वामिनः आगत्य मया सह वदन्ति तर्हि मम आध्यात्मिकाः अनुभवाः यथार्थाः इति भावयामि इति तदनुगुणं ते स्वयम् आगत्य मया सह उक्तवन्तः